अस्मद्गुरुभ्यो नमः। ॐ नमो नारायणाय। अथ श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणकवचं नाम अष्टमोऽध्यायः। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्याबुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा हिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच ऋतः पुरोहितस्त्वोष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाशृणु। श्रीविश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रबुदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरुः उर्वोरुदरे हृद्यधोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमधापि वा करन्यासं ततः कुर्याद् द्वादशाक्षरविद्यया। प्रणवाद्यकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदयवोङ्कार विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये नकारं शिखयान्यसेत्। वेकारं नेत्रयोर्युङ्यान्नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं षडन्तं तत्सर्वं दिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत्। ध्येयं षड्भक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्ठगुणोष्ठबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यातो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्याः त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूधपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्म्यपतंश्च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वधविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादा नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादध योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवाद्दयाननो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपध्याद्वन्द्वाद् भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाषाण्डगणात् प्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्याद्गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराण्ये मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उत्तर्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं। दन्दग्धिदन्दग्ध्वरिसैन्यमाशु कक्षं यथा वातसखोहुताशः। गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमदप्रेतमातृ पिशाचविप्रग्रहघोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्दि छिन्दि। चक्षुंषि चर्मन् शतचन्द्रचादय द्विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयास्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोमश्छन्दोमयः प्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः। बुद्धीन्द्रियमनःप्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्छयत्। सच्चेनानेन सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सच्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्ताद् अन्तर्बहिर्भगवान्नारसिंहः। प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः। मघवन्निदमाख्यातं वर्म नारायणात्मकं। विजेष्यस्यन्यासायेन दंशितोऽसुरयूधपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा। पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते। न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित्। ఇమాం విద్యాం పురా కశ్చిత్ కౌశికో ధారయన్ ద్విజః యోగధారణయా స్వాంగం జహౌ సమరుధన్వని తస్యోపరి విమానేన గంధర్వపతిరేకదా యయౌ చిత్రరథ స్త్రీభిర్వృతో యత్ర ద్విజక్షయః గగనాన్యపతత్ సద్యః సవిమానో హ్యవాక్షిరాః సవాలఖిల్యవచనాదస్థీన్యాదాయ విస్మితః ప్రాప్య ప్రాచ్యాం సరస్వత్యాం స్నాత్వా ధామ స్వమన్వగాత్. శ్రీశుక ఉవాచ యైదం శృణుయాత్ కాలే యో ధారయతి చాధృతః తం నమస్యంతి భూతాని ముచ్యతే సర్వతో భయాత్. ఏతాం విద్యామధిగతో విశ్వరూపాచ్ఛతక్రతుః త్రైలోక్యలక్ష్మీం భుజే వినిర్జిత్య మృధే సురాన్. ఇతి శ్రీమద్భాగవతే మహాపురాణే షష్ఠస్కంధే నారాయణవర్మోపదేశో నామ అష్టమోధ్యాయః. ఓం తత్సత్. సర్వే జనాః సుఖినో భవంతు.